ॐ पयः पृथिव्यां पय ओषधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तो मह्यां मा कामधेनुसमुद्भूतं सर्वेषां जीवनं परं पावनं यज्ञहेतुश्च पयः स्नानाय गृह्यताम्। भगवते श्रीसाम्ब सदाशिवाय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ दधिक्राब्णो अकारिखं जिष्णोरस्वस्य वाजिनः सुरभिनो मुख।